श्रीरामं भूयो भूयो नमाम्यहम्। अयि भो मान्याः स्वातन्त्र्यस्य अमृतमहोत्सवतया केन्द्रीय संस्कृत विश्वविद्यालयस्य सूचनानुसारेण पूर्णप्रज्ञ संशोधन मंदिरेण संस्कृतज्ञ स्वातंत्र्यवीर स्मृति व्याख्यानमाला आयोजितेति विदितमेव तत्र भवतां समेषाम्। अस्यां व्याख्यानमालायाम् अस्मिन् दिने गलगली रामाचार्यः इत्यस्मिन् विषये प्रियं व्याख्यानं कर्तुम् अत्र समुपस्थितो वर्तते डा वेंकटेश कुलकर्णी महाभागः। प्रायः कवित्वं शास्त्रवेत्रत्वं च नैकत्र समाविष्टे दृश्येते लोके, परन्तु वेंकटेश कुलकर्णी महाभागे तु विशेषतः कवित्व शास्त्रित्वयोः समावेशो वर्तते। द्वैत वेदान्ते नवीन न्याये मीमांसायाञ्च नदिष्णोऽयं विद्वान् स्वयं कविः भूत्वा विश्वेश विजयचम्पूः इति चम्पूकाव्यं, प्रमद्वरा परिणयम् इत्यादि नाटकानि च निर्ममे। परमपूज्यानां कीर्ति शरीराणां श्री श्री विश्वेश तीर्थ श्रीपादानां सविधे समधीत सुधांत वेदांत ग्रंथः डॉक्टर कुलकर्णी महाभागः तैरेव स्थापितात् पूर्णप्रज्ञ संशोधन मंदिरतः मीमांसा विषये PhD पदवीं प्राप्य इदानीं पूर्णप्रज्ञ विद्यापीठ स्नातकोत्तर संस्कृत पाठशालायां मीमांसा विभागे प्राध्यापको भूत्वा वाङ्मय सेवां कुर्वन् अस्ति। वेंकटेश कुलकर्णी महाभागः अष्टावधानादि कार्यक्रमैः संस्कृत क्षेत्रे परिचितो वर्तते। कुलकर्णी महाभागो कंची जनाली परीक्षां दत्वा तैः प्राप्त सन्मानो विराजते। अयं कुलकर्णी महाभागः अद्य अन्तर्जालेन आयोजितायां संस्कृतज्ञ वीरस्मृति व्याख्यानमालायां गलगली रामाचार्यः इति विषये स्वीयं व्याख्यानं प्रस्तोतुम् अत्र समुपस्थितो वर्तते। श्रीमते विद्वद्वर्याय डा वेंकटेश कुलकर्णी महाभागाय संशोधन मंदिर पक्षतः स्वागतं स्वागतं स्वागतं। तथा अत्र अंतर्जाल मध्ये भागगृहीतृभ्यः सर्वेभ्यः विद्वद्वर्येभ्यः श्रोतृभ्यश्च हार्द स्वागत वचनानि व्याहरामि। इदानीं वेंकटेश कुलकर्णी महाभागः स्वीय व्याख्यानेन अस्मान् तोषयतु इति प्रार्थये। श्री गुरुभ्यो नमः। हरि ओम। सुमतिभिरनुमेयं शुभ्रकायं सखायं सुखमयमनपायं मुक्त्युपायं विमायं नृहयमहममेयं ध्येयमाम्नाय गेयं सदयमसदजेयं श्रीसहायं भजेयम्। परम पूज्यान गुरुचरणान श्री विश्वेशतीर्थ श्रीपादान पूर्णप्रज्ञ विद्यापीठस्य कुलपतीन् तथा पूर्णप्रज्ञ संशोधन मंदिरस्य अध्यक्षस्थानम् अलंकुर्वाणान् परम पूज्यान् श्री विश्वप्रसन्न तीर्थ श्रीपादान् अभिवन्द्य निदेशकान् आचार्य नागसंपिगे महोदयान् अभिवन्द्य विदुषः
शंकरनारायणाचार्यान्, रंगनाथकट्टियाचार्यान्, माधवाचार्यान् सर्वानपि अभिवन्द्य वीरस्मृतिमालायां गलगली रामाचार्यः इति विषयमधिकृत्य किञ्चित् वक्तुम् इच्छामि। अनेके वीराः अस्मिन् महोत्सवे चिन्त्यन्ते, इमे च कवयः अत्र चिन्त्यन्ते। कवीनां चिन्तनस्य कः सन्दर्भः, चिन्तनं कथं युक्तं वा भवेत् इति शङ्का उदेति। एते तु खड्गमादाय न रणाङ्गणं प्रविष्टवन्तः, न कस्यचित् शिरः अपहृतवन्तः। कथं वा एते वीराः भवन्ति कवयः? एतेषां चिन्तनम् अधुना कथम् उचितं भवति इति शङ्का केषाञ्चित् भवेत्। किन्तु इदम् अत्यन्तम् उचितम् इति भाति। यद्यपि एते न खड्गम् आदाय रणाङ्गणं प्रविष्टवन्तः, तथापि एतेषां कवीनां वाणी एव कृपाणि। यथा एतेषां वाणी सहृदय हृदय मनोहारिणी, तथा रिपूणां प्राणहारिणी अपि भवति। अतः एते नितरां स्तुत्याः। एतेषां वाचो विलासैः उत्कण्ठिताः बहवः रणाङ्गणे प्रविश्य दुर्जनान् मारितवन्तः इत्यत्र नास्ति संशीतिः। अतः अवश्यम् एते कवयः स्तुत्याः भवन्ति। महतः गलगली रामाचार्यस्य माहात्म्यं, तस्य वैभवं, काव्यपद्धतिं च चिन्तयितुं मादृशस्य अल्पस्यापि अवकाशः प्रदत्तः अनया संस्थया इति अहं पुनः पुनः निदेशकवर्यान् सर्वानपि सदस्यान् अभिवन्द्य किञ्चिदिव वक्तुमिच्छामि। गलगली रामाचार्यः इत्येव प्रसिद्धाः एते। गलगली इति कृष्णानद्याः तीरे विद्यमानः घोषः, कृष्णायां घोषः, गङ्गायां घोषः इतिवत् कृष्णायां घोषः गलगली इति। एतद्वंशे उत्पन्नाः सर्वेपि कवयः, विद्वांसः, सदाचारसम्पन्नाः, अनेकैः मठाधीशैः मानिताः, वाक्यार्थगोष्ठीषु कोविदाः। नरसिंहाचार्यः इति कश्चित् प्रसिद्धः गलगली कुले पूर्वमासीत्। तस्य षड् अपत्यानि, तत्र पञ्चमः अयं रामाचार्यः। नरसिंहाचार्यस्य अनेके षट्पुत्राः। अण्णय्याचार्यः ज्येष्ठः, ततः परं सुब्रह्मण्याचार्यः इति द्वितीयः, चतुर्थः भवति कूर्माचार्यः, पञ्चमः अयं रामाचार्यः। अस्य अध्ययनं प्राक् ज्येष्ठस्य कुर्माचार्यस्य निकटे एवं सुब्रह्मण्याचार्यस्य निकटे अभूत्। एते सर्वेपि गलगली कुलीनाः कृष्णातीरे अवसन्, कृष्णाजलमेव अपिबन्, तथापि तेषां हृदयं, तेषां शरीरं च न कृष्णं,
किन्तु शुक्लमेव। स्वच्छहृदयाः शुक्लवर्णाः अत्यन्तं मनोहररूपाः एते सर्वेषां प्रियाः आसन्। तत्रापि विशिष्य रामाचार्यः ज्येष्ठस्य कुरुमाचार्यस्य निकटे, कुरुमाचार्यः गलगली पंढरीनाथाचार्यस्य पिता। गलगली पंढरीनाथाचार्य एव गलगली रामाचार्यस्य विषये बहु संग्रहं कृतवान्। सः स्वयं कविः पंढरीनाथाचार्यः, राष्ट्रप्रशस्ति भाक्। तादृशः कविः रामाचार्यस्य विषये बहु निरूपयति। रामाचार्यः पूर्वं कुरुमाचार्यस्य निकटे अध्ययनं कृतवान्। एते सर्वेपि अत्यन्तं कर्मठाः, सदाचारसम्पन्नाः, विद्वांसश्च। द्वैतवेदान्ते अनितरसाधारण्यं पाण्डित्यं तेषां वर्तते। कुर्माचार्यः तत्पिता नरसिंहाचार्यो वा प्रतिदिनं शतकुंभ परिमित जलस्नानं करोति स्म। एवं अत्यन्तं श्रद्धा कर्मसु तेषां वर्तते। तथापि वैदुष्यमपि अनितरसाधारणं वर्तते। तन्निकटे अस्य प्रागध्ययनं समभूत्। ततः परं सुब्रह्मण्याचार्यस्य निकटे, ज्येष्ठभ्रातुः निकटे अध्ययनं सम्पन्नम्। एवम् अनेकेषां विदुषां निकटे अध्ययनं कृत्वा न्यायशास्त्रे, व्याकरणशास्त्रे, मीमांसाशास्त्रे, विशिष्य अलङ्कारशास्त्रे प्राभवं प्रापद्यत। वेदान्तेषु अत्यन्तं वैदुष्यमेतेषां सत्यध्यानतीर्थश्रीपादानां निकटे अध्ययनं सम्पन्नं। तेषां स्तुतिरपि अनेन महात्मना कविना क्रियते। एतादृशः कविः स्वातन्त्र्यस्य विषये बहूनि पद्यानि रचितवान्। अस्य पद्यरचना चातुर्यं कथम् आसीत्? कदाचित् पंढरीनाथाचार्यः प्रशस्तिम् आदातुं प्रधानमन्त्री इंदिरा गांधी महोदयायाः निकटं गच्छति। तदा गलगली पंढरीनाथाचार्यः इति नाम शृणोति सा प्रधानमन्त्री महोदय। तदा गलगली इति उपपदं श्रुत्वैव सपदि रामाचार्यं स्मृत्वा वदति, गलगली रामाचार्याणां भवतश्च कः सम्बन्धः? गलगली रामाचार्याः पितुः नेहरू महोदयस्य विषये अपि पद्यानि रचितवान्। तानि पद्यानि अधुनापि मम करणे सन्ति इति सा अभिहितवती। गांधी महोदयस्य विषये पद्यानि रचितानि तेन। स्वातन्त्र्य विषये बहूनि पद्यानि रचितानि। यानि पद्यानि श्रुत्वा एव बहूनां वीराणां युद्धोत्साहः सम्पन्नः। तादृशः कविः गलगली रामाचार्यः। भवतः तस्य च कः सम्बन्धः इति पृष्टं तया। तदा गलगली पंढरीनाथाचार्येण अभिहितं, मम पितृव्यः, मम गुरुः, मम कवित्व प्रोत्साहदायकः, कविता प्रापकः महात्मा सः गलगली रामाचार्यः। तादृशः गलगली रामाचार्यः। प्रशस्तिमहं तस्मै दातुम् इच्छामि इति सा अभिहितवती। किन्तु तत्काले सः दिवङ्गतः आसीत् इत्यपि श्रुत्वा तस्याः खेदोऽपि जातः। अयं कविः
आचार्य अन्ये किञ्चित् म्यूट् कुर्वन्ति चेत् सम्यक् भवति। अन्येपि सर्वे म्यूट् कुर्वन्तु। अयं कविः एकः विषयः उच्यते पंढरीनाथाचार्येण। अधिकमासे प्रायः तेन प्रतिदिनं 10-15 श्लोकाः निर्मिताः एव। न एकोऽपि तादृशः दिवसः अस्ति यस्मिन् अह्नि महात्मना अनेन एकं पद्यं न रचितम् इति। प्रत्यहं कानिचन पद्यानि रचितानि एव। तानि च पद्यानि अनायासेन निर्मितानि। कमपि कोशमादाय व्याकरणग्रन्थमादाय सन्देहं परिहृत्य पद्यानि न रचितानि। अनायासेन अनेन कविना पद्यानि रचितानि। तत्र न कोऽपि क्लेशः आसीत्। किन्तु अस्य पद्यानि तथा सुन्दराणि मनोहराणि, सर्वेषां हृदयम् आवर्जयन्ति, सहृदयानां हृदयम् आवर्जयन्ति। तत्र एकः श्लोकः महाकवीनां पूज्यानां वादिराजश्रीचरणानां स्मर्यते। अशनि समकठोर मल्लघातो मृदुनि हरेरफलः कलेवरेभूत् मृदु सरस कवेः पुरः किमीड्य कठिन पदप्रिय काव्यकारशीला। अस्य रामाचार्यस्य पद्यानि पश्यामश्चेत् अत्यन्तं सरलता वर्तते। सरलतया तेषां बोधो भवति, तथैव सरसतापि वर्तते। प्रत्येकमपि पद्यं तेषाम् अत्यन्तं मनोहरम्, अर्थालङ्कारैः शब्दालङ्कारैश्च रञ्जकं भवति। अस्य कवेः पुरस्तात् अन्येषां कवीनां क्लेशेन रचितानां पद्यानां पराजयः नूनं भवति। तत्र एकम् उदाहरणम् उच्यते। चाणूरः आबाल्यं मल्लयुद्धं शिक्षितवान्। कृष्णः सह गोपालः व्रजे गाः आदाय चारयति स्म। किन्तु यदा युद्धम् अनयोः प्रवृत्तं तदा चाणूरस्य मुष्टिघातः कृष्णस्य क्लेशाय नाभवत्, किन्तु बालस्य किशोरस्य कृष्णस्य एकैकोऽपि मुष्टिघातः चाणूराङ्गभेदकः मर्मभेदकः आसीत्। कथम् इत्युक्तौ यः क्लेशेन शास्त्रमधीत्य क्लेशेन च पद्यं रचयति, यस्य सरसकाव्यं न भवति, सरलं न भवति, कोशमादाय क्लेशेन पद्यं रचयति, श्लोकं रचयति यः कश्चित्, सः नूनं सरसकवेः पद्यैः पराजितो भवति। तथा अत्यन्तं रमणीयानि सरसानि सरलानि पद्यानि अस्य महात्मनः कवेः। अनेन महाकाव्यं रचितं, यदुवंशमहाकाव्यम् इति। अस्माकं दौर्भाग्यवशात् तत् महात्मना अनेन वार्धके रचितमिति अपरिपूर्णं जातं। तथापि तस्य ये 10 सर्गाः सन्ति काव्यस्य, ते अत्यन्तं सहृदयानां हृदयं तोषयन्ति। तत्र संशयलेशोऽपि नास्ति। अनेन तस्य कवेः माहात्म्यम् अस्माभिः ज्ञातुं भवति। यस्मिन् वयसि तेन इदं काव्यं रचितम्, अपरिपूर्णमपि भवतु नाम इदं काव्यं रचितं महाकाव्यं, तस्मिन् वयसि
अस्माकं स्वयं भोजनं स्वयं अटनमपि दुश्शकं भवति। पूर्वतन स्मरणं, ग्रन्थस्मरणं, काव्यस्मरणं, पदस्मरणं, क्रियापदानां, अलङ्काराणां, ध्वनीनां सर्वेषामपि तत्र उद्भावनम् इदं सर्वमपि अत्यन्तं दुश्शकं। तस्मिन् वयसि अनेन महात्मना महाकाव्यं रचितम् इति अस्य महिमा विशेष एव। तत्र प्रथमतः मया स्वातन्त्र्यमधिकृत्य गान्धी महात्मानं, गान्धी महोदयम् अधिकृत्य, एवं चक्रमधिकृत्य, राष्ट्रध्वजमधिकृत्य यानि पद्यानि रचितानि तानि कानिचित् श्राव्यन्ते। ततः परम् अन्यान्यपि पद्यानि यथा कालं श्रावयितुम् अहम् इच्छामि। अस्य काव्योदन्वतः रामाचार्य काव्यमिति उदन्वान्, रामाचार्य काव्योदन्वतः लहरीषु तीरे एव विहरणं कर्तुं वयम् इच्छामः। रत्नाकरस्य तीरे स्थितवतोपि, तीरे अवगाहनं कुर्वतोपि रत्नानि लभ्यन्ते इति काव्यरत्नाकरस्य इदं वैशिष्ट्यम्। अन्यस्य उदधेः गाढम् अवगाहमानस्यैव रत्नानि कानिचित् अनर्घ्याणि लभ्यन्ते वा इति संशयोऽप्यस्ति। किन्तु अस्य रत्नाकरस्य तीरे विहरणं कुर्वतोपि अवश्यं रत्नानि लभ्यन्ते एव इति अस्य काव्यरत्नाकरस्य वैशिष्ट्यं वयं मन्यामहे। तादृशस्य रामाचार्य काव्योदन्वतः लहरीषु कासिचित् विहरणमधुना कुर्महे। स्वराज्य रत्नाकर इति कश्चन प्रबन्धः तेन निर्मितः। तत्र काश्चन लहर्यः अनेन उद्भाविताः। स्वदेशीय लहरी, टोपी लहरी इत्यपि काचित् लहरी वर्तते, टोपी लहरी इति। गान्धी महोदयस्य शिरस्त्राणं विषयं कृत्वा तेन पद्यानि रचितानि। चक्रलहरी इति, गान्धी चक्रं यदासीत् येन च सत्सु स्वातन्त्र्यविषये उत्साहः महात्मना गान्धी महोदयेन उत्थापितः, तादृशं चक्रमादाय पद्यानि कानिचित् निर्मितानि। कारागृहलहरी इति काचित् अपरा लहरी वर्तते। इत्येवं बह्व्यः लहर्यः सन्ति। स्वातन्त्र्यम् अवलम्ब्य अनेन महात्मना निर्मितानि। अत्र प्रथमतः मङ्गलपद्यं बहु मनोहरं निर्मीयते तेन। शुभानि श्रीजानिर्दिशतु दयया नीरदरुचिः, प्रपन्नां पाञ्चालीमविशः शुचालीढहृदयाम्, परित्रायन् लीला विस्रमरदुकूलालिरचना, कुविन्दो गोविन्दो विकसदरविन्दोपममुखः। शिखरिणी वृत्ते पद्यानि रचितानि। अत्यन्तं मनोहर शिखरिणी भवति। गोविन्दः कीदृशः? कुविन्दः गोविन्दः। दुकूलालि रचना कुविन्दः, परित्रायन् लीला विस्रमर दुकूलालि रचना कुविन्दः। द्रौपद्याः कृते यः वस्त्राणि दत्तवान् तादृशः कुविन्दः गोविन्दः। श्रीजानिः शुभानि दिशतु इति मङ्गलम् अनुष्ठीयते। सः श्रीकृष्णः प्रपन्नां पाञ्चालीम् अविशः शुचालीढ हृदयाम्
दुस्सह दुःखेन अत्यन्तं क्लिष्ट स्थाने स्थितां द्रौपदीं रक्षितवान् श्रीकृष्णः। तादृशः श्रीकृष्णः शुभानि दिशतु इति। समग्रोऽपि भारतदेशः क्लेशे वर्तते, पराधीनतायाम् अस्वातन्त्र्ये वर्तते। वैदेशिकाः आङ्ग्लाः अत्र राजस्थानेषु स्थित्वा अस्मान् दमयन्ति, क्लेशयन्ति। अतः श्रीकृष्णः एव अस्मभ्यं शुभं दिशतु इति अत्र मङ्गलपद्यं रचयित्वा कविः वदति। अत्र अनेकानि पद्यानि सः निर्मिमीते। स्वदेशीयोदञ्चद्वसन सुरधेनुं श्रयसदा। स्वदेशीय उदञ्चद्वसन सुरधेनु, सुरधेनुः वसन सुरधेनुः वसन सुरधेनुं श्रयसदा इति सः चरमपादः सर्वेषु पद्येषु चरमपादः एतादृशः भवति। एवं रीत्या सः 250 श्लोकान् अत्र अस्यां लहर्यां रचितवान्। सरोजाक्षशौरिः सकरुणकटाक्षं विकिरतु। अस्वातन्त्र्ये वर्तामहे, भारतदेशः पराधीनो जातः, अतः श्रीकृष्णः अस्माकं स्वातन्त्र्यं यथा भवति तथा कृत्वा अस्मान् रक्षतु इति प्रार्थनां कुरुते। ददाना सद्बुद्धिं श्लथयति च मालिन्यमचिरात्। अशेषं या वैदेशिकवसन दुर्वासन हृदाम्। सकृत्पाठादेव स्फुरण जननी गालवकृता। महात्मप्रीत्यै सा भवतु निजदेशीयलहरी। निजदेशीयलहरी इयं महात्मप्रीत्यै भवतु। गालवकृता, गालव वंशे उत्पन्नेन गलगले रामाचार्येण कृता इयं स्फुरणजननी। सकृत्पाठादेव, अस्य पठनं सकृत् क्रियते चेदेव किं भवति? सद्बुद्धिं ददाना मालिन्यं श्लथयति। या सद्बुद्धिं ददाति एवं मालिन्यं श्लथयति। अचिरादेव वैदेशिक वसन दुर्वासन हृदां मालिन्यं श्लथयति। वैदेशिकाः ये वर्तन्ते तेषां वसन विन्यासः येषां भवति। एवं तादृशानां पुरुषाणां परिचारकाः ये भवन्ति तेषां हृदये यन्मालिन्यमस्ति। वस्तुतः इमे स्वजनाः, किन्तु स्वजनानां परिचारकाः जाताः। अतः तेषां हृदये मालिन्यं यदस्ति तन्मालिन्यापनोदने इदं क्षमम् अत्यन्तं समर्थम् इति सः कविः निरूपयति। एवं रीत्या स्वदेशीय लहरी इति लहरी निर्मिता। अनिर्बन्धं द्वीपान्तर सतत संचार चतुरां। क्षणादार्यक्षोणी द्रविणतटिनीं विस्तृततमाम्। निवर्तेमान् लोकानवतिः निराहार तृषितान्। स्वदेशीयोदञ्चद्वसन सुरधेनुं श्रयसदा। स्वदेशीय उदञ्चद्वसन सुरधेनुम्। इयं सुरधेनु। सुरधेनुः अपेक्षितं सर्वमपि ददाति। भारतभूमामेव अत्रत्य कार्पासेनैव निर्मितानि यानि वसनानि
तादृश वसनानि दातुं समर्था इयं सुरधेनुः इमां श्रया आश्रय अनिर्बन्धं द्वीपान्तर सतत संचार चतुराम् इदं वसनम् उपादाय यथेच्छं सञ्चारः भवितुमर्हति। केषाञ्चन मनसि क्लेशः अस्ति, विदेशगमनं कर्तव्यं चेत् वैदेशिकवसनेनैव गन्तव्यम् इति। किन्तु महात्मा गान्धी महोदयः तथा न कृतवान्। सः इदं वसनमादायैव साम्प्रदायिकं भारतीयं वसनं तदुपवीय एव सर्वत्र सञ्चारं कृतवान्। तत्र क्लेशः अपि नास्ति। द्वीपान्तर सतत संचार चतुराम् इति निरूपयति। क्षणात् आर्यक्षोणी द्रविण तटिनीं विस्तृततमाम् अत्यन्तं विस्तृता भवति। वैदेशिकानि वसनानि तु अत्यन्तं लघूनि भवन्ति। इदं च वसनम् अत्यन्तं विस्तृतं भवति। खादी वसनं यत् तेन निर्मितं महात्मना गान्धी महोदयेन, एवं इदं वसनं धृत्वा एव सर्वत्र अटनमपि कृतवान्। एवं रीत्या तस्य वर्णनमपि क्रियते। एवं टोपी वर्णनं क्रियते। गान्धी टोपी वर्णनं। गान्धी टोपी लहरी इत्येव काचित् लहरी वर्तते। यदा लोकादेव प्रसभमधिकारोद्धतजनः प्रसर्पत् कोपान्धो भवति गुरुतापाकुलधिया सहस्रांशोर्विश्वप्रसृतमहसः कौशिक इव सदा गान्धी टोपी ज्वलतु हृदि पापीयसि नृणाम्। गान्धी टोपी सा पापीयसि हृदि नृणां पापीयसि हृदि ज्वलतु इति। सदा गान्धी टोपी ज्वलतु हृदि पापीयसि नृणाम् इति समस्तानां पद्यानां चर्मः पादः। तत्र कविना उच्यते इयं टोपी या वर्तते सा ज्वलनं करोति कौशिकः इव। यस्य दर्शनादेव प्रसभमधिकारोद्धतजनः अधिकारेण अत्यन्तम् उन्मत्तः वैदेशिकः जनः गुरुतापाकुलधिया प्रसर्पत् कोपान्धो भवति। अत्यन्तं तापः भवति। गान्धी टोपीं धृत्वा शिरस्त्राणं धृत्वा कश्चन पुरुषः अटति चेत् तम् अवलोक्यैव अत्यन्तं तापः परेषां भवति। वैदेशिकानाम् उन्मत्तानाम् अधिकारिजनानां तापः भवति। एते सर्वेपि स्वातन्त्र्य संग्रामः इति अस्मान् इतः अन्यत्र प्रेषयितुम् आङ्ग्लदेशमेव प्रेषयितुम् एते सन्नद्धाः इति तेषां कोपः तापः सर्वोऽपि भवति। सहस्रांशोः यथा सूर्यः सर्वत्र स्वकिरणान् प्रसारयति, एवं इयं टोपी तस्याः तेजः तस्याः अंशवः सर्वत्र प्रसृताः विश्वप्रसृतमहसः। नृणां मूर्धारूढा परिहरति मेधामलमलम् चिरं सारा सारा कलन सुविचारान् वितरति भजन्ति या दम्भाचलदलन दम्भोलितुलना सदा गान्धी टोपी ज्वलतु हृदि पापीयसि नृणाम्। इयं गान्धी टोपी नृणां हृदि ज्वलतु ज्वलनं करोतु। कीदृशी इयम् इत्युक्तौ इयं नृणां मूर्धारूढा सति मानवानां शिरसि
इयं टोपी विलसति चेत् किं करोति? शिरसि विद्यमान शिरसः एव किञ्चित् सम्पादयति। किं सम्पादयति? मेधामलम् अलं परिहरति। बुद्धेः मलं किञ्चित् अस्ति चेत्, मेधामलं धारणाशक्तेः न्यूनता काचित् वर्तते चेत्, गान्धी टोपी शिरसि ध्रियते चेत् तर्हि शिरसः बुद्धिचातुर्यं भवति इति उच्यते। मेधामलम् अलं परिहरति। एवं सारासार कलना सुविचारान् करोति। शिरसि धृता इयं टोपी किं करोति? किं सारं किम् असारम् इति विवेचना कौशलं प्रददाति। इयं दम्भाचल दलन दम्भोलि तुलनां भजन्ति। अहंकारः दर्पः यः वर्तते पर्वत इव, तस्य भेदने अत्यन्तं समर्थः। परेषां वैदेशिकानां यः दर्पः, वयं नायकाः, एते सर्वेपि अस्माकं परिचारकाः इत्येवं रीत्या यः दर्पः तेषां बुद्धौ वर्तते, तस्य भेदने यथा अचलस्य भेदने दम्भोलिः नाम वज्रायुधमेव अत्यन्तं समर्थं भवति, तद्वदेव दुराचाराणां वैदेशिकानां बुद्धेः यः दर्पः वर्तते, हृदये यः दर्पः वर्तते, अचल इव तस्य भेदने अत्यन्तं समर्था भवति, सदा सन्नद्धा भवति। इयं टोपी भजन्ति या दम्भाचल दलन दम्भोलि तुलनां, सदा गान्धी टोपी ज्वलतु हृदि पापीयसि नृणाम्। भजत्यल्पं मूल्यं स्वयमतितरां साधुचरिता, विशुद्धं चात्मानं शिरसि दधतां भारत भुवां। स्वदेश प्रेमाख्यं प्रदिशति महार्हामलमणिं, सदा गान्धी टोपी ज्वलतु हृदि पापीयसि नृणाम्। अत्यन्तं मनोहरं पद्यं। गान्धी टोपी अस्याः मूल्यं कियत् वर्तते? मूल्यम् अत्यन्तं न्यूनमेव। यद्यपि न्यूनं मूल्यमस्याः, तथापि अनर्घां मणिं प्रदिशति। किं प्रददाति? अनर्घं मणिं प्रददाति। स्वदेश प्रेमाख्यं प्रदिशति महार्हामलमणिम्। अल्पं मूल्यं स्वयं भजति, तथापि स्वदेश प्रेमाख्यं प्रदिशति महार्ह अमलमणिम्। यः शिरसि गान्धी टोपीं धरति, तस्य देश प्रेम इति अमलमणिः भवति। स्वयं अत्यन्तम् अल्पं मूल्यं भजन्ति अपि इयं टोपी अमलमणिं प्रददाति इति अस्याः गान्धी टोपेः माहात्म्यम् इति एवं रीत्या कविः वर्णयति। ददाति स्वालम्बे सुमतिमविलम्बे न पठताम्, निरस्यत्यालस्य ज्वरभरमवश्यं बलहरम्। असच्छङ्कातङ्कं हरति परकैङ्कर्यसुलभम्, चिरञ्जीयात्सेयं सुखजल झरी चक्रलहरी। ततः परं कविः चक्रलहरी इति काञ्चन लहरीं निर्मितवान्। टोपी लहरी इति एका लहरी वर्तते, चक्रलहरी इति अपरा लहरी। गान्धी चक्रं यद्वर्तते, अनन्तरं चक्रमेव ध्वजे चिह्न अभूत्। तादृश चक्रस्य विषये कविः वर्णयति। चक्रलहरी या वर्तते सा सुमतिं ददाति, स्वालम्बे सुमतिं ददाति। आत्मावलम्बनं कर्तव्यं, परालम्बनं न कर्तव्यम् इत्येवं रीत्या अस्माकं शोभनां बुद्धिं जनयति।
अविलंबेन स्वालंबे सुमतिं ददाति। तत्र प्रासोऽपि वर्तते, त्रासः नास्ति, प्रासः परं वर्तते। अविलंबेन स्वालंबे सुमतिं ददाति। आलस्य ज्वरभरम् अवश्यं परिहरति। बलहरम् आलस्य ज्वरभरं निरस्यति, परिहरति। असच्छङ्कातङ्कं हरति। परकैङ्कर्य सुलभम्। अस्माकं हृदये कश्चन आतङ्कः। वयं यदि स्वातन्त्र्यम् अनुभवामः, स्वतन्त्रा भवेम, तर्हि अस्मद्देशस्य स्थितिः का भवेत् इति बहूनां तत्काले शङ्का आसीत्। एते वैदेशिकाः तथा बुद्धौ स्थापितवन्तः, शङ्कां स्थापितवन्तः। असतां तादृशी शङ्का आसीत्। इयं या शङ्का वर्तते, अनेन च अनया च यश्च आतङ्कः, जनानाम् अस्मदीयानां यः आतङ्कः, अयमेव आतङ्कः परकैङ्कर्य सुलभः। परेषां कैङ्कर्ये अस्माकम् आतङ्क एव कारणम्। अस्मदीयानां पूर्वेषां केषाञ्चित् आतङ्कः आसीत्। अयमेव आतङ्कः परकैङ्कर्ये अत्यन्तं, परेषां कैङ्कर्यार्थम् अत्यन्तं सुलभः आसीत्। इदं परिहरति, इमम् आतङ्कं परिहरति इयं चक्रलहरी इति कविः वर्णयति। कीदृशं चक्रम्? रमाचक्रस्पर्धिस्तनयुगलविक्रीतहृदयः सदा वेधश्चक्रप्रमुखसुरचक्रेण विनुतः अरक्षद्यो नक्रात् गजपतिमनुक्रोशजलधिः प्रसन्नस्यश्चक्री भवभयमपक्रामयतु नः। प्रथमतः चक्री स्तूयते, चक्रधरः श्रीकृष्णः स्तूयते। चक्रेण नक्रवदनं विनिपाट्य गजं रक्षितवान्, एवं सुरचक्रं पालितवान्, सुरवृन्दं पालितवान्। तादृशः चक्री स्तूयते। अनन्तरं गृहाणेदं चक्रं हरिकर लसच्चक्रमहितम् इति एकं पादमवलम्ब्य कविः अनेकानि पद्यानि रचयति। इदं चक्रं गृहाण। कीदृशं चक्रम् इत्युक्तौ हरिकर लसच्चक्रमहितम्। हरिकरे श्रीकृष्णस्य हस्ते चक्रमस्ति, तद्वत् अत्यन्तं महितम् इदं चक्रं गृहाण। समन्तादश्रान्तं भ्रमणकुतुकं सम्भ्रमवशात् शिरांसि क्षिप्रं विभ्रमयति विदेशीयवणिजाम् स्वदेशे सावेगं स्थिरयति चलन् वित्तनिचयम् गृहाणेदं चक्रं हरिकरलसच्चक्रमहितम्। कथमस्ति पद्यम्? इदं चक्रं सदा भ्रमति, भ्रमणकुतुकं समन्तात् अश्रान्तं भ्रमणकुतुकं। श्रमः न भवति। चक्रस्य श्रमः कीदृशः? अश्रान्तं भ्रमणकुतुकं। शिरांसि क्षिप्रं विभ्रमयति विदेशीयवणिजाम्। वैदेशिकाः व्यापारं कर्तुम् अत्र आगच्छन्ति, स्वदेशीयवसनानि अत्र आनयन्ति। तानि वसनानि अत्र विक्रीय धनानि अर्जयितुम् अत्र प्रवर्तन्ते, किन्तु विदेशीयवणिजां शिरांसि क्षिप्रं विभ्रमयति। इदं चक्रं यदस्ति, इदं शिरोभ्रमणं कारयति। कुतः? चक्रं सर्वेपि गृहे गृहे संस्थाप्य ततः तन्तून् उत्पाद्य ततः वस्त्राणि इमे उत्पादयन्ति। गृहे गृहे वसनानि कुर्वन्ति, खादी वसनानि कुर्वन्ति। इमानि वसनानि कृत्वा स्वकीयानि वसनानि एव परिधाय परिभ्रमन्ति एते पुरुषाः स्त्रियः एताश्च अत्र भारतदेशे। ततः अस्माकं वसनानां व्यापारे एव न भवति।
अस्माकं धनार्जनं न भवति इति शिरोभ्रमणं परकीयानां भवति। शिरांसि क्षिप्रं विभ्रमयति विदेशीय वणिजाम् स्वदेशे सावेगं स्थिरयति चलं वित्तनिचयम्। अत्र किं करोति? चलं वित्तनिचयम्। सम्पत् अत्रत्य इयं गच्छति, परदेशं गच्छति, तादृशी स्थितिः उत्पन्ना। तदा गान्धी महोदयेन क्रान्तिः एका कृता। अत्र चक्रमादाय गृहे गृहे वसनानि उत्पाद्य देशीयं वसनं धृत्वा अस्माभिः अटनीयम् इति। तदा चलं वित्तं स्थिरं जातं। कविः वर्णयति, चलं वित्तनिचयं स्वदेशे स्थिरयति। तादृशम् इदं चक्रम्, इदं ग्रहाणेदं चक्रं हरिकर लसच्चक्रमहितम् इत्येवं रीत्या कविः वर्णयति। एवम् अन्या काचित् लहरी वर्तते, बहिष्कार लहरी। बहिष्कुरु विदेश भूवसन पापिनं तं सदा। विदेश भूवसन पापिनं, वैदेशिकं वसनं यः परिधाय अटति सः पापीयान्, सः बहिष्कार्यः इत्येवं रीत्या कानिचन पद्यानि रचितानि अनेन महात्मना। अपारधन भारतो मुदित भारतो नारतम् नितान्तमशन क्षति व्यसन वेदना भाजनम् अकारिबलहारिणा सुख विहारिणा येनः बहिष्कुरु विदेश भूवसन पापिनं तं सदा। विदेश भूवसन पापिनं सः बहिष्कार्यः। सः किम् अपराधं कृतवान्? अपार धनभारतः। तस्य पुरुषस्य बहु धनमस्ति। तद्वशात् किं करोति सः? मुदित भारतः अनारतं नितान्तम् अशन क्षति व्यसन वेदना भाजनम् अकारी। अत्र इतः वस्त्राणि अविक्रीय अक्रीत्वा वैदेशिकानि वस्त्राणि क्रीत्वा सः तानि वस्त्राणि परिधाय भारतस्य क्लेशं जनितवान्। अशन क्षति व्यसन वेदना भाजनम् उत्पादितवान्। तादृशः पुरुषः बहिष्कार्यः। प्रसिद्ध वसुधाभिधां भरतदेश संधारिताम् अशेष वसु संचय प्रलयतो निरर्थां परम् चिकीर्षति ददंश्च यो बत मुमूर्षतां हर्षतो बहिष्कुरु विदेश भूवसन पापिनं तं सदा। भारत भूमेः वसुधा इति नाम। वसुधा इत्यस्य कः अर्थः? वसु धत्ते इति वसुधा, सम्पदं धत्ते। अस्याः भूमेः वसुधा इति प्रसिद्धा अभिधा। प्रसिद्ध वसुधाभिधां भरतदेश संधारितां। भरतदेशेन या अभिधा धृता वसुधा इति अभिधा, ताम् आख्यां नाशयति, निरर्थां करोति। अशेष वसु संचय प्रलयतः संपदः नाशेन निरर्थां करोति। चिकीर्षति अपि च मुमूर्षतां ददत् मरणेच्छां जनयति। तादृशः पुरुषः बहिष्कार्यः इत्येवं रीत्या कविना गालवेनीयं निर्मिता शर्मदायिनी परिष्कृत बहिष्कार लहरी स्यान्मुदे सताम्। दुर्जनानां क्लेशाय सज्जनानां सन्तोषाय इयं परिष्कृत बहिष्कार लहरी मया निर्मिता इति वदति। एवं कारागृह लहरी इति काचन लहरी निर्मिता। तदारंभे श्रीकृष्णः स्तूयते। जनिः कारागारे वसतिरपि वृन्दावन भुवि प्रकृत्या सम्मुग्धाः प्रिय सहचरा गोपशिशवः
तथापि त्रैलोक्योद्धरण निपुणो यस्य महिमा समां पायाद्देवो धृततरमपायान् मुरहरः। श्रीकृष्णः माम् अपायात् पायात् कीदृशः इत्युक्तौ सः श्रीकृष्णः कारागारे एव उत्पत्तिम् अलभत। सः सः श्रीकृष्णः कारागारे यद्यपि देवदेवः तथापि कंसस्य कारागृहे एव जन्मापि तस्य जन्म तत्र जातम्। एवं सः कुत्र उषितवान् इत्युक्तौ वृन्दावने उषितवान्। वृन्दावने गोपैः सह गोपबालैः सह उषितवान्। गाः रक्षितवान्। तथापि सः त्रैलोक्योद्धरणक्षमः सः श्रीकृष्णः अस्मान् पायात् अपायात् पायात् इति कविः वर्णयति। कारागृहे अंडमान निकोबारे तत्र द्वीपे इमे अस्मदीयाः क्लेशे निपतिताः। अतः इयं कारागृह लहरी तान् उद्धर्तुं क्षमा भवेत्। श्रीकृष्णः तान् पायात् इत्येवं रीत्या कारागृह लहरी महात्मना कविना निर्मिता। इत्येवं बहूनि पद्यानि रचितानि स्वातन्त्र्यमधिकृत्य कारागृहे निवसतः जनान् अधिकृत्य एवं गान्धी टोपीम् अधिकृत्य चक्रम् आधृत्य एवं वैदेशिकं वसनं दूषयितुं स्वदेशीयं वसनं भूषयितुं च इत्येवं रीत्या अनेकानि पद्यानि महात्मना गलगली रामाचार्येण निर्मितानि। केवलं रामाचार्यस्य तानि पद्यानि एव न मया प्रस्तोतव्यानि, किन्तु रामाचार्यस्य परिचयोऽपि कारयितव्यः। तत्परिचयः तन्मात्रेण न भवति। तदतिरिच्य अनेन कविना अनेकानि पद्यानि रचितानि। तत्र कानिचन पद्यानि अहं श्रावयितुम् इच्छामि। अश्वधाटी पद्यानि रचितानि तेन। अश्वधाटी पद्यमेव अत्यन्तं दुष्करम्। शङ्कराचार्यैः भगवत्पादैः पद्यानि अश्वधाट्यां निर्मितानि। ततः परं जगन्नाथपण्डितेन अश्वधाटी पद्यानि रचितानि। वादिराजश्रीचरणैः दशावतारस्तुतिः इति तत्र अश्वधाटी पद्यानि रचितानि। इत्येवं महात्मभिः कैश्चिदेव अश्वधाटी पद्यानि रचितानि। अत्यन्तं क्लिष्टा सा अश्वधाटी। तत्र प्रत्येकस्मिन्नपि पादे प्रत्येकस्यापि यतौ द्वितीयाक्षरप्रासः अपेक्षितः। हुंकार पूर्वमथ टंकारानादमति पंकावधार्य चलिता लंकाशिलोच्चय विशंकापतद्भिदुरशंकासयस्य धनुषः लंकाधिपो मनुतयंकालरात्रिमिव शंकाशताकुलधिया स्तंकालदंडशतसंकाशकार्मुक शराङ्कान्वितं भज हरिम्। इत्येवं रीत्या प्रत्येकस्मिन्नपि पादे प्रत्येकस्यापि यतो द्वितीयाक्षरस्य प्रासः इत्येवं रीत्या समग्रे श्लोके द्वादशाक्षराणां तौल्यम् अपेक्षितम्। इदं च अत्यन्तं क्लिष्टं भवति। द्वितीयाक्षरप्रासः अत्यन्तं क्लिष्टः। तादृश अश्वधाट्य अनेन तत्रापि विशिष्य काक्षरप्रासः खाक्षरप्रासः गाक्षरप्रासः घाक्षरप्रासः ङाक्षरप्रासः इत्येवं रीत्या पद्यरचना या वर्तते कवेः कौशलम् आवेदयति। श्रीकण्ठस्थ
श्रीकंठ संस्तुतमभीकं श्रियोलवलिपाकं जयच्छुतितमं शुचितम श्रीकं रहास मधुरा कन्यका दृगवलोकं यदुत्तम शिशुम् साकं व्रजे मृगदृशा कञ्जमुग्धकरया कन्दुकोत्सवरतम् स्तोकं स्तवीमि शिर आकम्पकोल्लसितमाकन्द सौरभपदैः। अर्थवर्णनं न करोमि, केवलं पद्यानां निरूपणमेव करोमि। केवलं काक्षरेण का कि इत्येवं रीत्या प्रासेन पद्यानि रचितानि। राका निशाकर समाकार रम्यवदनाकामिनीति कुमते नैका वहन् हृदि वृथा कामनाः किमिति शोकाकुलो भवसिरे नाकादि दिव्यतमलोकाधिपालनुतमेकान्ततो घहृतये श्रीकान्तमिन्दुरुचिनीकाशहासमुखमाकारयस्व हृदये इत्येवं रीत्या पद्यानि वर्णे सन्ति। अपि च तस्य अत्यन्तं मनोहरं पद्यं राकोल्लासि निशाकरामलकरन्यक्कारपारङ्गमाः नन्दं कन्दलयन्तु नन्दजनुषो मन्दस्मितस्यांशवः राधायाः चन्दनन्ति कुचयोर्हरन्ति कण्ठे कचे मल्लीयन्ति रतावसान समये क्षौमन्ति ये ह्रीजुषः। श्रीकृष्णस्य मन्दस्मितस्य अंशवः कीदृशाः सन्ति इत्युक्तौ राकोल्लासि निशाकरामलकरन्यक्कारपारङ्गमाः पूर्णिमा चन्द्र किरण प्रभा न्यक्कारे प्रभवः एवं राधायाः कुचयोः हरिचन्दनन्ति कंठे हारन्ति कचे मल्लीयन्ति रतावसान समये त्रिजुषः राधायाः क्षौमन्ति वस्त्रमिव भवन्ति। एवं रीत्या अंशवः मन्दस्मितस्य अंशवः श्रीकृष्णस्य मन्दहासस्य अंशवः इत्येवं रीत्या वर्णनमस्ति। एकैकमपि पद्यम् अत्यन्तं मनोहरम् अर्थगर्भितं प्रासगर्भितं च वर्तते। इत्येवं रीत्या महाकवेः अस्य महाकविमनेन महात्मना रचितम्। अतः महाकविः अयं गलगली रामाचार्यः। तस्य माहात्म्येन पंढरीनाथाचार्योऽपि कविः अभूत्। एवं सः अपि राष्ट्रपतिपुरस्कारम् अलभत। इत्येवं रीत्या अयं महाकविः मधुरवाणी इति काञ्चन पत्रिकां सम्पादितवान्। इत्येवम् अनेकानि पद्यानि खण्डकाव्यानि महाकाव्यं स्तोत्राणि अनेन महात्मना रचितानि। अस्य यद्यपि अहम् अस्य महाकवेः काव्यलहरीषु विहरणात् मोक्षम् आत्मनः नेच्छामि, अनीशोऽपि कालवशः सन् इतः विरतिम् इच्छामि। अस्य महात्मनः कवेः प्रत्येकमपि पद्यम् अत्यन्तं मनोहरं सुन्दरं। तत् पठित्वा एव अत्यन्तं मनसः मोदो भवति। अयञ्च कविः नितरां यशसा जयति अधुनापि लोकान् इति वक्तुमहम् इच्छामि। अहम् एतावदेव उक्त्वा, यद्यपि अहम् अस्य महात्मनः काव्योदन्वति गाढं न प्रविष्टवान्, कूले स्थित्वापि वेलानुकूलमेव किञ्चित् उक्तवान् इति विभावयामि। तादृशस्य अस्य कवेः विषये कुलकर्णि कुलजेन मया यदुक्तम्, अनेन दुकूलहारी श्रीकृष्णः प्रीयताम् इत्येव अभिधाय
गुरुचरणान् प्रणम्य निदेशकवर्यान् संपिगे आचार्यान् अभिवन्द्य शंकरनारायणाचार्यान् अन्याश्च विदुषः अभिवन्द्य मदीयात् वाग्व्यापारात् विरमामि। प्रणामाः, धन्यवादाः। नमस्कारः। एतावत् कालपर्यन्तं डा वेङ्कटेश कुलकर्णी महाभागः होरात्मके सुदीर्घ स्वीय व्याख्याने अनेकान् विषयान् निरूपितवान्। तत्र गलगली रामाचार्यः अयं महाकविः, अस्य कवेः जीवनविषये अनेन वेङ्कटेश कुलकर्णी महाभागेन अनेके विषयाः निरूपिताः। गलगली रामाचार्य महाभागः भ्रातुः कूर्माचार्यस्य निकटे, ज्येष्ठ भ्रातुः सुब्रह्मण्याचार्यस्य निकटे च अध्ययनं कृतवान्। एते सर्वेपि एतद्वंशीयाः सहोदराः स्वच्छहृदयाः शुक्लवर्णाः कवयः सन्ति इत्यपि अनेन वेङ्कटेश महाभागेन श्रावितं वर्तते। गलगली रामाचार्य महाभागः अनितर पाण्डित्यं प्राप्तवान्। मीमांसायां द्वैतवेदान्ते कृत भूरि परिश्रमः अयं महाकविः श्री सत्यध्यान तीर्थ श्रीपादानां निकटे वेदान्ताध्ययनं कृतवान् इत्यपि अनेन वेङ्कटेश महाभागेन उक्तं। स्वातन्त्र्यविषये बहूनि पद्यानि कविना रचितानि, यानि सरलानि मनोहराणि सरसानि वर्तन्ते। अक्लेशेन पद्यरचना चातुर्यम् अस्य कवेः आसीत्। अनेन कविना रचितानि यानि पद्यानि वर्तन्ते तानि अर्थालङ्कारभूयिष्ठानि शब्दालङ्कारभूयिष्ठानि च आसन् इत्यपि कुलकर्णी महाभागेन उक्तम्। अनेन कविना यदुवंशमहाकाव्यम् इति काव्यमपि रचितं, वार्धक्ये रचितं। तत्र 10 सर्गाः सन्ति। अपरिपूर्णमपि बहु सरसं वर्तते इत्यपि उक्तं। स्वातन्त्र्यम् अधिकृत्य, राष्ट्रध्वजम् अधिकृत्य, गान्धी महोदयम् अधिकृत्य अनेन कविना रचितानि पद्यानि कुलकर्णी महाभागेन अस्मान् श्रावितानि। तत्र स्वराज्यरत्नाकरः इति प्रबन्धः अनेन यः रचितः वर्तते, तत्र याः लहर्यः चक्रलहरी, टोपीलहरी, बहिष्कारलहरी, कारागृहलहरी, स्वदेशीयलहरी इत्यादि लहर्यः वर्तन्ते। यासु च अनेकानि सरसानि पद्यानि रसन्ति, तानि अनेकानि पद्यानि कुलकर्णी महाभागेन अस्मान् श्रावितानि वर्तन्ते। सदा गान्धी टोपी विषये तु यत् उक्तम् अनेन महोदयेन बहु समीचीनं वर्तते। सदा गान्धी टोपी जलतु हृदये पापीयसि नृणाम् इति अस्माकं सर्वेषामपि इदं प्रमोदस्थानं वर्तते यत् कुलकर्णी महाभागः गलगली रामाचार्य विषये अनेकानि पद्यानि उक्त्वा तेषां महाकवित्वं यद् वर्तते तत् प्रथयां चकार। अस्मै वेङ्कटेश कुलकर्णी महाभागाय पूर्णप्रज्ञा संशोधनमन्दिरपक्षतः कार्तज्ञं निवेदयामि। तथा अस्मिन् सत्रे ये भागग्रहीतारः विद्वांसः श्रोतारः सन्ति तेभ्यः सर्वेभ्योऽपि धन्यवादान् समर्पयामि। इदं सत्रं समाप्तं वर्तते। सर्वेषां शुभदिनम्।